देवं सम्प्रोक्ष्य आत्मानुगाग्रत्मणायोगं शिदारिषतो दध्नास्तपजामि। ओम शुक्रमसिद्ध्योतिरसितेजोषि देवो वस्विदोत्पुणात्मच्छिद्रेण पवित्रेण वसो सूर्य उदैनं गोपादृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टा प्रणजातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय वीदुषे नमो नमः उष्णीशिने गिरिचराय गुरुञ्चानां पतने नमो नमः इषुमध्योदन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आदित्यभ्यो सृगभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः। स्तुहि श्रुतङ्गत्तसदं विमानं मृगन्न भीमो वहत्तमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः। परिणो रुद्रस्य हेतुर्वणक्तपरिक्वेदस्य दुर्मदिनघायोः अवस्थिरा भगवद्भ्यस्तनुष्वाची नामकाकृते सहस्रार्धा सृशोजे रुद्रा